अग्निर्जिह्वां मनवः सूरचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभ्यः सूर्यामदेवा भद्रं पश्येमक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्वं सतनोभिर्मसेवहिदेवहितं जलायुः सतमिन्नु सरदो अन्तिदेवायत्राजग्राय रसन्धनो नाम्मा पुत्रासो यत् पितरो भवन्ति मानो मध्यारिदिक्तायुर्गन्धो अदितिर्दौरदितिरन्तरिक्षमतिर्माता सविता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तिरोपधयः शान्तिर्वनस्पतयः शान्तिः विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यदा समीहसे ततो नो अभयं कुरु सन्नः कुर्प्रजाभ्यो भयं न वसूयात् विश्वानि देव सवितर्दुरितानि पदासु वा यद्भद्रं तन्नयासु